केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्त स्वाध्याय पीठस्य शृंगेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्याय पाठः ध्वनिपाठः। सर्वेभ्यः नमस्काराः। पंचस्वरा इति ग्रन्थः आचार्य प्रथमकक्षायां विद्यते। एतस्य ग्रन्थस्य प्रणेता प्रजापतिदासः इति। इष्टदेवं नमस्कृत्य गोपालं कुलदैवतं श्री प्रजापतिदासेन क्रियते ग्रन्थसंग्रहः इति उक्तत्वात् प्रथमे मङ्गलश्लोके एव प्रजापतिदासेन ग्रन्थसंग्रहः क्रियते इति स्पष्टतया निरूपितम्। अतः एतस्य ग्रन्थस्य निरूपकः अथवा ग्रन्थप्रणेता प्रजापतिदासः सः किं निमित्तम् एनं ग्रन्थं निरूपयति अथवा ग्रन्थं रचयति इत्युक्ते अरिष्टविषयं ज्ञातुम्। यतः अरिष्टविषयस्य अरिष्टकारणात् जनाः जीवनं त्यजन्ति, अर्थात् मरणमपि प्राप्नुवन्ति। अरिष्टयोगाध्यायः इति बृहज्जातकादिषु ग्रन्थेषु प्रसिद्धः। जातानाम् आयुषः नाशकराः योगाः मुख्यतया अरिष्टयोगाः इति किल उच्यते। अतः स्वरशास्त्र अत्र पुनः पञ्चस्वराभिधः स्वराभिधः इति दत्तं। पञ्चस्वराः इत्येव नाम दत्तम् एतस्य ग्रन्थस्य। किमर्थं पञ्चस्वराः इति? स्वरशास्त्रानुरोधेन अपि अरिष्टयोगस्य निर्णयः अत्र विधीयते। अरिष्टयोगो नाम केवलं मरणमित्येव न, मरणासन्नस्थितिः, मरणासन्नक्लेशचिन्तनं तत् कथं कर्तुं शक्यते? पञ्चस्वराधारेण कथं कर्तव्यम् इति निरूपणमेव अस्य ग्रन्थस्य मुख्यः विषयः। अतः प्रथमभागे त्रिपताकी चक्रविधिः इति विषयाः, अनन्तरं स्वरविषयः, स्वरशास्त्रीयविषयः, ततो अन्ते ग्रहचक्राधारेण अर्थात् जातकचिन्तनार्थम् अपेक्षिताः केचन योगाः ग्रन्थान्तरात् स्वीकृताः अत्र योजिताः। एवम् एते सर्वेपि विषयाः अरिष्टयोगमधिकृत्य अथवा अरिष्टचिन्तनमधिकृत्य अयं ग्रन्थः प्रवर्तते इत्येव मुख्यः विषयः। अतः पञ्चस्वराः इत्येव। स्वराः तु पञ्च एव न सन्ति किल, किमर्थं पञ्चस्वराः इति नाम दत्तम् इत्यपि पुनः जिज्ञासा। तस्याः जिज्ञासायाः समाधानम् अग्रे निरूप्यते अस्मिन्नेव ग्रन्थे। तदा अनन्तरमेव पश्यामः। आदौ इष्टदेवं नमस्कृत्य गोपालं कुलदैवतं श्री प्रजापतिदासेन क्रियते ग्रन्थसंग्रहः इत्युक्तत्वात् व्याख्याने सुबोधिनी टीका इति व्याख्यानमस्ति। यत्र प्रजापतिदासनाम्ना गणकेन ग्रन्थसंग्रहः पञ्चस्वराभिधानस्य संग्रहः बालाद्य अरिष्टायुर्दायाद्य अरिष्टपरामर्शपुरस्सरं त्रिपताकी केतुपताकी केतुकुण्डली गुरुकुण्डली चेति विचारानुसारां देशान्तर्दशापरामर्शेन शुभाशुभनिर्णयः क्रियते इति एतस्य ग्रन्थस्य। अतः मया उक्तं त्रिपताकी चक्रम् इति, तेन सह केतुपताकी चक्रं, केतुकुण्डली चक्रं, गुरुकुण्डली चक्रम् इति अथवा गुरुकुण्डली केतुकुण्डली इति कश्चन विशिष्टः प्रकारः। एतानि चक्राणि संस्थाप्य ततः शुभाशुभफलनिर्णयो विधेयः कर्तव्यः इति विचारः। अतः आदौ किं करोति सः? कुलदैवतं गोपालम् इष्टदेवं च नमस्कृत्य, इष्टदेवं कुलदैवतं गोपालं नमस्कृत्य श्री प्रजापतिदासेन ग्रन्थसंग्रहः क्रियते इत्युक्तम्। अर्थात् अयं ग्रन्थस्य संग्रहः ग्रन्थः शास्त्रोक्त विषयाणां
संग्रहः शास्त्रोक्तान् विषयान् संगृह्य ततः ग्रन्थोऽयं निर्मीयते इति वा अथवा अस्मिन् ग्रन्थे बहूनां विषयाणां संग्रहः क्रियते इति वा अर्थः। इष्टदेवः गोपालः अथवा इष्टदेवः कुलदेवः च उभावपि एकः भवितुमर्हति। इष्टदेवो नाम स्वकीयमनसि अभीप्सिताम् इच्छां जनयति तादृशः देवः, सः गोपालः। अथवा कुलदेवः नाम तस्य पिता पितामहादिभिः पूजां स्वीकरोति यः, तादृशः देवः कुलदेवः इति उच्यते। इष्टदेवः प्रतिव्यक्ति भिन्नं भवितुमर्हति। कुलदेवस्तु तत्तत् कुले आराध्यमानः देवः, उभयमपि एकं भवितुमर्हति। कुलदेवः एव मम इष्टदेवः भवितुमर्हति नास्ति इति न। अतः अत्र इष्टदेवं कुलदेवं गोपालं नमस्कृत्य त्रिकरणपूर्वकं नमस्कृत्य प्रजापतिदासः पञ्चस्वराः इति नामकं ग्रन्थं सङ्गृह्णाति। तदा नवग्रहान् नमस्कृत्य देवीं सरस्वतीं ता प्रणिपत्य गुरुं किञ्चित् ज्योतिषशास्त्रं निरूप्यते इति पुनः उच्यते। पुनः देवीं सरस्वतीं नवग्रहां च नमस्कृत्य गुरुं च प्रणिपत्य गुरोः कृतेपि नमस्कारः। देवी सरस्वती देव्यै सरस्वत्यै नमः, नवग्रहेभ्यः नमः, गुरुभ्यः नमः इति उक्त्वा सः ज्योतिषशास्त्रं निरूपयितुं प्रवर्तते। किञ्चित् ज्योतिषशास्त्रे निरूपितः कश्चन लघुविषयः एषः। तं विषयम् अधिकृत्य निरूपयितुम् अथवा तं विषयं निरूपयति एषः प्रजापतिदासः। सस्य कुलस्य निरूपणं करोति। सद्वैद्यकुलजातेन परिहारः कृतो मया ज्योतिर्वित्सु च सर्वेषु ब्राह्मणस्य विशेषतः इत्यस्ति। अयं वैद्यकुले वैद्याख्यवंशे वैद्य इति सरनेम् उपनाम, तस्मिन् कुले जातः एषः प्रजापतिदासवैद्य इति। वैद्यकुले जातः मया परिहारः कृतः। परिहारो नाम शङ्कानिवारणरूपः परिहारः। केभ्यः? ज्योतिर्वित्सु ज्योतिषशास्त्रज्ञानां संशयाः ये सन्ति। ज्योतिषशास्त्रज्ञेषु अरिष्टविषये वा अन्येषु आयुर्निर्णयविषये वा अथवा आयुर्भञ्जकाः अरिष्टयोगाः ये सन्ति तद्विषयक सन्देहाः ज्योतिर्वित्सु यद्वर्तते तस्य निवारणार्थं विशेषतः मया परिहारः कृतः। तस्याः शङ्कायाः निवारणं मया अनेन क्रियते, अनेन ग्रन्थमाध्यमेन क्रियते। विशेषतः ब्राह्मणानां सर्वेष्वपि तत्रापि विशेषतः ज्योतिषशास्त्रज्ञाः ब्राह्मणाः एव न, विविधः कुले उत्पन्नाः ज्योतिर्विदः सन्ति। अतः अत्र विशिष्य ज्योतिर्विदः अपि अनेन उपकारं प्राप्नुवन्ति, उपकृताः भवन्ति ब्राह्मणाः अपि। ब्राह्मणस्य विशेषतः सर्वेषु ज्योतिर्वित्सु विशेषतः ब्राह्मणस्य उपकाराय मया सद्वैद्यकुलजातेन परिहारः कृतः इति श्लोकस्य तात्पर्यम्। एवं सद्वैद्यकुलजातेन परिहारः कृतो मया ज्योतिर्वित्सु च सर्वेषु ब्राह्मणस्य विशेषतः इति श्लोकस्य अर्थः। अनन्तरम् उच्यते वराहकृतसूत्रेण यत्किञ्चित् क्रियते मया ज्योतिर्विदः प्रपश्यन्तो ग्रहाणां सुविचारतः इत्यस्ति। ज्योतिषशास्त्रज्ञेषु प्रथमः पौरुषेयः ग्रन्थः वराहमिहिराचार्यस्य बृहज्जातकग्रन्थः। अतः कश्यपस्य पराशरस्य एवं जैमिनेः इति वचनानि यानि भवन्ति तानि सर्वाण्यपि अपौरुषेयाणि इत्येव ज्ञायते। यतः ते ऋषयः द्रष्टारः मन्त्रद्रष्टारः भवन्ति इत्यतः तैः यानि वाक्यानि उक्तानि तानि अपौरुषेयाण्येव वाक्यानि इति गृह्यते सामान्यतः लोके। अतः पौरुषेयेषु ग्रन्थेषु वराहमिहिराचार्यस्य ग्रन्थः प्रथमः।
एवं वराहकृतसूत्रेण यत्किञ्चित् क्रियते, मया यत्किञ्चित् क्रियते, यत्किञ्चित् मया वराहकृतसूत्रेण अर्थात् वराहमिहिराचार्येण उक्तं विषयम् अनुसृत्य प्रायः एषा अरिष्टाध्यायं स्मरति वा इति चिन्तयामि। यतः तत्र स्वरशास्त्रस्य वा अथवा त्रिपताके चक्रस्य वा अस्मिन् ग्रन्थे ये विषयाः निरूप्यन्ते ते विषयाः तेषां विषयाणां मूलं वा बृहज्जातके बृहत्संहितायां न लभ्यते, किन्तु कथमेषः तद्वदति इति न ज्ञायते, किन्तु एवं वक्तुं शक्यते अरिष्टविचारः आयुष्यनिर्णयपरः विचारः अनिष्टयोगाः च बृहज्जातके निरूपिताः। तादृशस्य एव चिन्तनम् अरिष्टस्य आयुर्नाशकराणां योगानां चिन्तनम् अस्मिन् ग्रन्थे क्रियते इत्यतः एतत् उक्तं स्यात् वराहकृतसूत्रेण इति। अतः वराहमिहिराचार्येण कृतेन सूत्रेण मया यत्किञ्चित् क्रियते नाम पञ्चस्वरा इति नामकं ग्रन्थम् अहं ग्रथयामि, रचयामि। तत् ज्योतिर्विदः शास्त्रज्ञाः भवन्तः ग्रहाणां सुविचारतः अर्थात् ग्रहाणाम् आधारेण निरूप्यमाणानि चक्राणि, गुरुकुण्डले केतुकुण्डले केतुपताके त्रिपताके इत्यादि चक्राणि ग्रहाणाम् आधारेण निरूप्यन्ते। एवं ग्रहाणां सुविचारतः ज्योतिर्विदः प्रपश्यन्तु, अवलोकयन्तु, शुभाशुभफलनिर्देशं कुर्वन्तु भवन्तः। मया उपदिश्यमानानि सूत्राणि अथवा क्रमम् आधारीकृत्य फलनिर्णयं यच्छन्तु भवन्तः इति आदिशति आचार्यः। एतस्य मूलं कुतः इत्युक्ते वराहकृतसूत्रमेव। वराहमिहिराचार्येण सूत्ररूपेण ये विषयाः निर्दिष्टाः ते विषयाः एव मम कृते प्रेरणादायकाः। तान् आधारीकृत्य एव एते विषयाः प्रवृद्धाः सन्ति अत्र इति विचारः। अनन्तरं पञ्चमे श्लोके पञ्चस्वराभिधानं च ग्रन्थं निधनसंशयं किञ्चिदुद्देश्यगम्यं च स्वल्पं वक्ष्यामि शाश्वतम्। ज्योतिर्विद्भिः पुरा सर्वैः कृतो निर्णयविस्तरः तन्मादिव्ययपर्यन्तं राशिचक्रे व्यवस्थितम्। अपास्य मरणं जीवं प्रपश्यन्ति शुभाशुभम् मरिष्यति यदा दैवात् को भुङ्क्ते तच्छुभाशुभम्। तस्मात् सर्वं प्रयत्नेन आयुस्थानं विचिन्तयेत् बालस्य जन्ममात्रेण जन्मारिष्टं विचारयेत् इति विचारः प्रस्तूयते। पञ्चस्वराभिधानं ग्रन्थं निधनसंशयं ग्रन्थं स्वल्पं शाश्वतं किञ्चिद्देश्यगम्यं च वक्ष्यामि इति कथयति। पञ्चस्वराभिधानः अयं ग्रन्थः निधनसंशयरूपः अर्थात् निधनस्य आयुषः निर्णये। आयुः इत्युक्ते किम्? जननात् मरणपर्यन्तं विद्यमानः कालः एव आयुः इति पदेन विधीयते। अतः आयुः गतम् इत्युक्ते मरणं प्राप्यते। अतः आयुर्निर्णयपरः एषः ग्रन्थः इति सूचना। निधनसंशयं पञ्चस्वराभिधानं ग्रन्थम् शाश्वतफलदायकम् अनन्तफलदायकम् स्वल्पं किञ्चिदुद्देश्यगम्यम्। एतस्य ग्रन्थस्य अध्ययनात् परं ज्ञायते अत्र किमस्ति? अत्यन्तं लघुविषयः। विषयचतुष्टयं विषयपञ्चकम् उक्तं, तदर्थम् एतावान् श्रमः स्वीकृतो वा इति मनसि उत्पद्येत। तथा न चिन्तनीयं। किञ्चित् किन्तु उद्देश्यगम्यं तत् अत्यन्तं फलदायकं। निधनविषये चिन्तनार्थम् अपेक्षिताः अथवा अरिष्टये चिन्तनार्थम् अपेक्षिताः सकलाः विषयाः, सकला चिन्तनक्रमः, सकलाः चिन्तनक्रमाः अत्र निर्दिष्टाः शाश्वतफलदायकाः इमे सन्ति इति स्वल्पं वक्ष्यामि तद्वक्ष्यामि इति आचार्यः वदति। पुरा सर्वैः ज्योतिर्विद्भिः तन्वादिव्ययपर्यन्तं राशिचक्रे व्यवस्थितं तन्वादिव्ययपर्यन्तं निर्णयविस्तरः कृतः। पूर्वं बहुभिः आचार्यैः ज्योतिर्विद्भिः राशिचक्रे लग्नादिभावाः 12 भावाः संकल्प्य ततः
फलादेशः कथं कर्तुं शक्यते इति विस्तृतं विवेचनं कृतं। पुरातनैः बहुभिः ज्योतिर्विद्भिः तथा कृतमस्ति। किन्तु एतादृशफलानि कदा अनुभोक्तव्यानि अथवा अनुभूयन्ते जीवनमस्ति चेदेव। जीवनं नाम जननकालात् मरणपर्यन्तं विद्यमानः कालः। सः कालः समीचीनश्चेत्, आयुः वर्तते चेत् 12 भावैः निरूप्यमाणानि फलानि अनुभूयन्ते। अर्थात् लग्नतः शरीरस्य चिन्तनं, द्वितीयभावात् कोशस्य, तृतीयभावात् सहोदरस्य, एतानि सर्वाण्यपि फलानि जीविते सत्येव अनुभूयन्ते। यः मृतः तेन एतानि फलानि अनुभूयन्ते वा? तत् नास्ति। अतः अपास्य मरणं जीवं प्रपश्यन्ति शुभाशुभं सः कथयति मनुष्यन्ति यदा दैवात् को भुङ्क्ते तच्छुभाशुभम्। अतः यदि मरणकालम् अदृष्ट्वा शुभाशुभ अपास्य मरणं जीवस्य मरणम् अपास्य शुभाशुभं ये प्रपश्यन्ति, अर्थात् मरणकालम् अविचार्य ये जातकफलचिन्तनं कर्तुं प्रयतन्ते, सः मरिष्यति, दैवात् मरिष्यति। भवन्तः फलनिर्देशं कुर्वन्ति, 10वर्षे तस्य भाग्यं प्राप्यते, 20 वयस्कः जायते चेत् सः राजपदवीं प्राप्नोति, किन्तु तस्मिन् जातके 2 वर्षे सः मरणं प्राप्नोति इति लिखितमस्ति। तादृशयोगः दृश्यते। तदा 10 वर्षस्य वा 20 वर्षस्य वा फलेन किं लाभः नास्ति। यदि सः दैवात् मरिष्यति, मरणं प्राप्नोति, तत्शुभाशुभं को भुङ्क्ते? शुभाशुभफलं भोक्तुं शरीरमपेक्षितं, तत् शरीरमेव नष्टं, मरणं प्राप्नोति, तदा फलप्राप्तिः कथं भवति? न जायेत। अतः तस्मात् सर्वप्रयत्नेन आयुस्थानं विचिन्तयेत्। अतः सर्वप्रयत्नेन सर्वविध योगान् दृष्ट्वा अवलोक्य विचिन्त्य आयुः बलिष्ठं वा, जीवनकालः दीर्घः वर्तते वा, कालयुक्तं जीवनं चेत् सर्वाणि शुभाशुभफलानि अथवा शुभफलानि अनुभोक्तुं शक्नोति। तत् पश्यन्तु भवन्तः। अतः किं कर्तव्यं? बालस्य जन्ममात्रेण जन्मारिष्टं विचारयेत्। बालस्य जन्ममात्रेण, जन्म जायते, जातकम् अवलोक्यते, जन्मारिष्टविचारः चिन्तनीयः। जन्मारिष्टम् अस्ति वा? अतः एव वयं जन्मकालिकग्रहस्थितिं विलोक्य पञ्चमारिष्टदोषः वर्तते वा, अरिष्टयोगाः सन्ति वा इति आदौ चिन्तयामः। तदस्ति चेत् तस्य निवृत्तिः 6 मासाभ्यन्तरे कर्तव्यं भवता इति वयम् आदेशं यच्छामः पृच्छकाय। अनन्तरं पुत्रस्य उद्योगादिविषये चिन्तनम् अनन्तरमेव, विद्यायाः उद्योगस्य वा चिन्तनम् अनन्तरमेव। अतः सामान्यतः 12 वर्षपर्यन्तं जातकस्य फलनिर्देशः सामान्यतः न क्रियते, न कर्तव्यमिति। तथा अनारोग्यम्, असौविध्यं, क्लेशः इत्यादि जातं चेत् तस्मिन् सन्दर्भे वयं पश्यामः, तद्विषयकं चिन्तनं कर्तव्यं। किन्तु पदप्राप्तिः, पदवीप्राप्तिः इत्यादि विषयाः न चिन्तनीयाः इत्येव विचारः। एवम् अत्र जन्मारिष्टस्य चिन्तनं कर्तव्यम् आदौ इति विचारः। अतः अरिष्ट इति शब्दस्य भवन्तः जानन्ति, अरिष्टं तु शुभाशुभे इति। वैदिकाः अरिष्टं जास्तु इत्यनेन शुभं भवतु इति निर्दिशन्ति, किन्तु ज्योतिषे अरिष्टपदात् वयम् आयुर्नाशकाः योगाः इत्येव चिन्तनं कुर्मः। आयुः पूर्वं परीक्षेत पश्चाल्लक्षणमादिशेत् अनायुषान्तु मर्त्यानां लक्षणैः किं प्रयोजनम् इति श्लोकस्यापि अयमेव अर्थः। तस्मिन् श्लोके उक्तः एव विषयः अत्र श्लोकान्तरेण कथितः। एवं जन्मारिष्टं चिन्तयेत्। कथं चिन्तयेत्? तदर्थमेव अयं ग्रन्थः इदानीं विरच्यते इत्यभिप्रायः।
भाषा संस्कृतम् अतुल भाषा संस्कृतम् सुकृति जनहृति परिलसित शुभ वरद भाषा संस्कृतम् भुवन भाषा संस्कृतम् भवन भाषा संस्कृतम् भरत भुवि परिलसित काव्य मनोज्ञ भाषा